आरम्भं करोतु कृपया। वन्दना महोदय। करोमि। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। हरि ओं नमः सर्वेभ्यः। तर्हि मुद्रणं भवति इति दृश्यते वा आम् गोकुल महोदय? आम् अस्तु उत्तमं। सर तर्हि अग्रे सर्तुं शक्नुमः। तस्मात् पूर्वं यदि गतकक्षायां याः अंशाः अस्माभिः पठिताः तेषां विषये कश्चन प्रश्नः अस्ति चेत् चर्चां कुर्मः। गृहपाठं कृतं सन्ति वा प्रश्नः? नो चेत् अग्रे सरेम। प्रश्न अस्ति। हरि ओम्। हरि ओम् वदतु। गले on the page number 112 is द्वे प्रश्ने अजगराः गिलन्ति गिलन्ति इत्युक्ते किमिति वा? swallow गिलन्ति आम् तर्हि ये न वदन्ति कृपया म्यूट् मध्ये एव तिष्ठन्तु। प्रायः अत्र बहु कश्चन शब्दः श्रूयते। तर्हि गिरा महोदय अष्टाध्यायी.com इति वेब्सैट् जानाति वा? अस्माकं बहुवारं तस्य उपयोगं क्रियते खलु। दृश्यते वा मम स्क्रीन्? आम् तत्र धातुपाठः इति विभागः अस्ति। तत्र गत्वा तत्र साक्षात् गिलन्ति इत्यपि भवति तत्र अन्वेषणं कर्तुं शक्नोति। उदाहरणार्थं दृश्यामि अत्र गिलन्ति इति। क्षम्यताम्। दृश्यते? दृश्यते। तर्हि अत्र अस्ति भवतु गिलन्ति। तर्हि अत्र निगरणे इत्युक्ते टु ईट् टु स्वालो तस्य एव रूपं। लट् परस्मैपदी प्रथमपुरुष बहुवचनरूपं। लट् लकार वर्तमानकाल परस्मैपदं प्रथमपुरुष बहुवचनम्। अन्यानि रूपाणि अपि अत्र द्रष्टुं शक्नुमः। एतादृशानि रूपाणि। ग्रू इति अस्ति दीर्घऋकारः। तस्य पर्यायरूपाणि अपि दत्तानि अत्र। गिरन्ति गिलन्ति See, that's why I got confused because it was saying giranti and gilanti. अस्तु अस्तु। तर्हि पर्यायरूपाणि सन्ति अत्र। अत्र तस्य विषये सूत्रमपि दत्तमस्ति। तस्य इदानीमेव चिन्ता मास्तु। विभाषा इत्युक्ते विकल्पः पर्यायः। कुत्र पर्यायः अस्ति कुत्र नास्ति इति दत्तमस्ति। तस्य विषये अनन्तरं द्रक्ष्यामः। किन्तु धातुः गृ निगरणे इत्युक्ते हिन्दीभाषायां निगलना इति श्रुतं वा? निगलना इत्युक्ते टु सालो। देर् वी डु नाट् से निगलना इत्येव वदामः खलु। सः एव अर्थः निगरणे। रकारस्य स्थाने लकार आगच्छति तत्र प्रादेशिकभाषायां। टु ईट् टु स्वालो तस्य बहुवचनरूपम्। अजगराः इत्युक्ते crocodile No. no Is it? No. Ajagara is python. तस्यापि अयमेव धातुः रूपं। गुरु गर् गराः See, it अजगराः। says girami. See, gira is a voice, right? तत् भिन्नं। Speech. तत् प्रायः That's a भिन्नं। binna. And up here I saw girami and I got confused. I'm like, okay, let me. प्रायः तस्य गिर् धातुः तस्य प्रायः। नो चेत् भवति वा शब्दे? आम् गृ एव धातुः भिन्ने पदे अन्यं वाक्यमस्ति। टु सौण्ड् टु टाक्। सः एव धातुः भिन्ने गणे
भिन्नार्थे आगच्छति। दृश्यते वा अत्र? आम् अयमेव धातुः चुरादिगणे अपि अस्ति, तस्य अर्थः विज्ञाने इति। गुरु एव गकारात् परं दीर्घऋकारः गुरु धातुः, षष्ठे गणे निगरणे, नवमे गणे शब्दे, दशमे गणे विज्ञाने। एतेषु अर्थेषु एकमेव धातुः भिन्नेषु गणेषु अपि दृश्यते। स्पष्टं? तर्हि प्रायः गिरा इत्यस्य व्युत्पत्तिः अस्मात् धातोः इति मन्ये, नवमगणस्य गृ धातोः, क्षम्यताम्। अत्र दत्तं नास्ति, तस्य चिन्ता मास्तु, अग्रे आगच्छति। गृह्णन्ति इति अस्ति भगवद्गीतायाम् 11 अध्याये, तस्य धातोः एव रूपम्। अस्तु, तर्हि एतादृशम् अन्वेषणं कर्तुं शक्नुमः। तत्र अन्ये अपि विषयाः दत्ताः सन्ति। अन्यः प्रश्नः? क्रीणाति इत्युक्ते किम्? क्रीणाति वा? विक्रयणम् इति श्रुतं खलु? विक्रयणम् इत्युक्ते न श्रुतं? क्रीणाति इस् बायिङ्ग्। नो, प्रीणाति। प्रीणाति इस्, गेस कीजिए, मेक अ गेस, यू विल मोस्ट लाइकली बी राइट। एन्जॉय। आम्। प्रीणाति प्रायः दीर्घ अस्ति वा? दीर्घ। प्रीणाति एतावदस्ति वा? अत्र कदाचित् अत्र अस्ति, प्रिय कान्तौ, टु साटिस्फाई, टु लव, प्रेम शब्दः आगच्छति खलु? प्रेम। प्रेमः। धातु कः? प्रिय धातुः, okay. प्रियतर्पणे का। This was in the question. I wasn't sure. So. Okay. अयमेव धातुः नवमगणस्य क्रियादिगणस्य। क्रीणाति प्रीणाति तत्रैव आगच्छति। उत्तमम्। अन्यः? अन्यः प्रश्नः अस्ति वा? प्रायः गृहपाठं सर्वैः न कृतं वा? कृतम्। अस्तु। तर्हि अग्रे सरेम। अत्र अग्रिमः पाठः अस्ति 18 अध्यायः धीरमाता विदुला इति। तत्रापि सः एव विषयः, विधिलिङ्गलकारस्य विषये। अत्र किं भवति इत्युक्ते आत्मनेपदी धातूनां विधिलिङ्गरूपाणि कथं भवन्ति, तथैव आत्मनेपदी धातूनां लङ्गलकाररूपाणि च कथं भवन्ति इति विषयद्वयम् एकत्र एव मिलित्वा अत्र अस्मिन् अध्याये निरूपणं भवति, तयोः विषययोः। तर्हि अत्र कथा अस्ति, पठामः। अस्य विषये कश्चन प्रश्नः? आत्मनेपदी परस्मैपदी धातुः इति वयं जानीमः। पठति परस्मैपदी, लभते आत्मनेपदी। अस्माकं लकाराणाम् अपि अध्ययनं भवति। तत्र मुख्यतया के लकाराः? लट् लकारः, वर्तमानकालः। वदतु अग्रे। प्रामुख्येन लङ् लकार भूतकाल। उत्तमम्। अनन्तरं लृट् लकार भविष्यकाल। बहु उत्तमम्। अनन्तरं लोट् लकार आज्ञार्थे। अनन्तरं विधिलिङ्ग् लकार। तत्र कः अर्थः? संभावना। विद्यार्थे संभावना। उत्तमं। विद्यार्थे इत्युक्ते विधेः अर्थः भवति, नो चेत् संभावनायाः अर्थः। श्वः वर्षा भूयात्, कल बारिश हो सकती है, होगी कि नहीं न जानीमः, संभावनार्थे। तथैव सोमवासरे कार्यालयं गच्छेत् इति अहं विद्यार्थी।
तत्र सम्भावना नास्ति, विधि एव खलु, गन्तव्यमेव तादृशम्। अस्माकं व्यवहारार्थवे उदाहरणं दत्तवान्। प्रायः विधि इत्युक्ते यथा वेदेषु दत्ताः विधयः तावत्। अस्तु, तर्हि अत्र आत्मनेपदीनः धातवः तेषां लङ्लकारः विधिलिङ्गलकारः च एते विषयाः। स्पष्टं? सन्दर्भः स्पष्टः खलु? भवान् धातवः बहुवचन इति गुरुवत्। गुरुवत् गुरुशब्दस्य रूपाणि वदन्तु एकवारं। गुरुः, गुरु, गुरवः। गुरुः एकवचनं, गुरु द्विवचनं, गुरवः बहुवचनं। तथैव धातुः गुरुः, धातु द्विवचनं, धातवः बहुवचनं, गुरुशब्दवत्। आत्मनेपदिनः योगीवत्, योगी, योगिनो, योगिनः। पथिन् इत्युक्ते न, पथिन् भिन्नमस्ति महोदय। भिन्नमस्ति। पथि इत्यत्र कश्चन भेदः अस्ति। कविवत् कविः नास्ति खलु। कविः इति इकारान्त अजन्तशब्दः। कविः, कवि, कवयः। कविः इत्यत्र प्रातिपदिकं किम्? कवि। शब्दमञ्जरी कुत्र गच्छति? कवि। कवि कवि इति प्रातिपदिकं, तस्य अन्ते कः वर्णः? कौ इकारः। तर्हि इ इति स्वरः। तर्हि अयं शब्दः अजन्तः। तर्हि रूपाणि कथं भवन्ति? कवि, कवि, कवयः, तथा अन्यानि रूपाणि प्रथमाविभक्तौ। योगी इत्यत्र किं भवति? योगिन् इति प्रातिपदिकम्। करिन्वत्, करिन्वत्, सत्यं, करिन्, योगी। अन्ते किमस्ति? नकारः। नकारः इति व्यञ्जनं, तर्हि हलन्तः इति वदामः। तस्य रूपाणि कथं भवन्ति? योगी, योगिनौ, योगिनः। उत्तमं। तर्हि आत्मनेपदी धातुः इति प्रथमा विभक्ति एकवचनरूपं। क्षम्यतां, किं जातम् अत्र? एतत् कस्मात् आगतः? अस्तु, आत्मनेपदी धातुः इति प्रथमा विभक्ति एकवचन रूपाणि, शब्दद्वयमेव। तर्हि आत्मनेपदी इति विशेषणं, धातुः इति विशेष्यः। तर्हि आत्मनेपदी इत्यस्य प्रातिपदिकं किं? योगिन्वत्, आत्मनेपदिन्। तर्हि रूपाणि आत्मनेपदी, आत्मनेपदिनौ, आत्मनेपदिनः। तर्हि बहवः, बहुवचने किं भवति? आत्मनेपदिनः। धातु इत्यस्य बहुवचनरूपं धातवः। तस्मात् एव अत्र किं दत्तमस्ति? आत्मनेपदिनः धातवः, प्रथमा विभक्ति बहुवचनरूपाणि। स्पष्टं? तथैव लङ्लकारः रामशब्दवत्, एकवचन अकारान्त पुल्लिङ्ग प्रथमा विभक्ति रूपं। विधिलिङ्गलकारः तथैव, यथा लङ्लकारः विधिलिङ्गलकारः च विसर्गात्, विसर्गस्य स्थाने शकारः सन्धिं भूत्वा। स्पष्टं? सर्वेषां पदानाम् अवगमनं। तर्हि पठामः। शिरीष महोदय पठतु। धीरमाता विदुला एतां कथाम् उच्चैः पठत्। सौवीरदेशे सञ्जयः नामः राजा अवर्तत। तस्य पिता वृद्धशत्रः, माता च विदुला। कदाचित् सञ्जयस्य राज्यस्थने सिन्धुराजेन सह युद्धं प्रावर्तत। यद्यपि सञ्जयः भीष्म अयुध्यत, तथापि तस्य सैन्यं पराजयम् अलभत। बहवः सैनिकाः अम्रियन्त।
अम्रियन्त। भीतः सञ्जयः प्राणान् रक्षितुं ततः पलायत। राजभवनम् आगतः सः अन्तःपुरं प्राप्य निरुत्साहतया अशेत। बहु उत्तमं प्रयत्नः महोदय। यथा भवता प्रयत्नः कृतः। यत्र कुत्रापि उच्चारणविषये कश्चन सन्देहः मनसि भवेत् तदा किं कुर्मः? केवलं शनैः पठामः। प्रत्येकस्य वर्णस्य उच्चारणं शनैः कृत्वा यद् उच्चारणं भवति तदेव भवति। संस्कृतभाषायां बहु सुलभमस्ति उच्चारणं। यथा ब्यूटी बट् ब्यूटी पुट् इति नास्ति संस्कृतभाषायां। यथा दत्तं तथैव पठेमः। बहु उत्तमं। तर्हि अत्र किं किम् अभवत्? सव्वीरदेशे सञ्जयः नाम राजा अवर्तत। सव्वीरदेशे किं रूपम्? सप्तमी सप्तमी विभक्ति। सप्तमी एकवचनं। सञ्जयः किं रूपम्? प्रथमा प्रथमविभक्ति एकवचन। उत्तमं। नाम इति अव्ययपदमिति चिन्तयतु इदानीं। नाम्ना, नाम्से। राजा किं रूपम्? प्रथमा एकवचन। उत्तमं। तर्हि अत्र राजा इति सञ्जयस्य विशेषणं। सञ्जयः नाम राजा, नो चेत् सञ्जय नाम इति चिन्तयतु। अवर्तत इति अस्माकं स्थूलाक्षरैः दत्तः नूतनः शब्दः। अवर्तत इति रूपं दृष्ट्वा किं वक्तुं शक्नुमः? अ उपसर्ग एव अस्ति। कदा दृश्यते? प्रायः भूतकाल लङ्गलकाररूपे खलु। पठति इत्यस्य लङ्गलकाररूपं किम्? अपठत्। बहु उत्तमं। पठति इति प्रथमाविभक्ति एकवचनरूपम् इति वयं जानीमः। तस्य एकनिमिषं दृश्यते वा उत्तमतया? आम्। तर्हि तस्य इत्युक्ते न पठति इत्यस्य पठधातोः इति चिन्तयन्तु। सौकर्यार्थम् अहं पठति इत्यस्य लङ्गलकाररूपम् इति वदामि। तर्हि किं भवति लङ्गलकाररूपम्? अपठत्। बहु उत्तमम्। अपठत्। अन्ते किमस्ति अत्र? कः वर्णः अन्ते? तकारः। अन्ते कः वर्णः इत्यस्य प्रश्नस्य उत्तरं किमस्ति? तकारः। तकारः व्यञ्जनं, तस्मात् कारणात् हलन्तः इति वदामः। स्पष्टं? तर्हि प्रथमवर्णः कः? अकारः। अन्तिमवर्णः? तकारः। तर्हि यत्र लङ्गलकाररूपं दृश्यते तत्र प्रायः आरम्भे अकारः इति वयं द्रक्ष्यामः, पश्यामः सर्वत्र खलु। अत्र कः शब्दः आगतः? अवर्तत। स्पष्टं? सव्वीरदेशे सञ्जयः नाम राजा अवर्तत इति वाक्यं। तर्हि आरम्भे अकारः, तेन किं ज्ञातुं शक्नुमः? लङ्गलकारः इति। अन्तिमं किमस्ति? अन्तिमवर्णः तकारः अस्ति वा? तकारः? अकारः। अत्र किं भवति? अकारः। शनिवासरस्य प्रातःकाले खलु। तर्हि अन्तिमे अकारः, न तु तकारः। तर्हि अत्र कश्चन भेदः दृश्यते। अपठत् इत्यत्र अन्ते तकारः, किन्तु अत्र तथा नास्ति। किमर्थं नास्ति इति प्रश्नः अस्माकं मनसि भवति चेत्, वर्तधातुः वर्तते। उत्तमं। वर्तधातोः रूपं किं? वर्तते। पठधातोः पठति। एतद् रूपम् आत्मनेपदी रूपं खलु। तर्हि तस्य लङ्गलकारे अवर्तत इति भवति, न तु केवलम् अवर्तत। तर्हि एतद् रूपं दृष्ट्वा एव वयं वक्तुं शक्नुमः अस्मिन् रूपे यः धातुः तस्य धातोः आत्मनेपदरूपाणि भवन्ति इति वक्तुं शक्नुमः। स्पष्टम्?
अग्रे किं भवति तत्र? अग्रिमे वाक्ये तस्य तस्य इत्युक्ते कस्य? सञ्जयस्य सञ्जयस्य। किं पिता? वृद्धक्षत्रः इति कश्चन नाम, किञ्चित् नाम। वृद्धक्षत्रः इति सञ्जयस्य पितुः नाम। तस्य माता, तस्याः नाम किं? विदुला विदुला इति। तद् स्पष्टमेव खलु। अग्रे किं भवति अस्मिन् वाक्ये? कदाचित् इत्युक्ते समय सूचयति किन्तु निश्चयेन न सूचयति। कदाचित्, sometime. समटैम्। कदाचित् किं? सञ्जयस्य समीपराज्यस्थेन सिन्धुराजेन सह युद्धं प्रावर्तत। तर्हि क्रियापदं प्रावर्तत। तर्हि प्रावर्तत इत्युक्ते किं? तस्य किञ्चित् अन्वेषणं कुर्मः। वर्तत is the same between the two. तर्हि अत्र किं भवति? उपसर्गः अस्ति प्र इति। प्र उपसर्गयुक्तः वर्तधातोः लङ्गलकाररूपं, तावदेव। न कश्चन भेदः अत्र एतेषु। अवर्तत प्रावर्तत सह एव धातुः। कः भेदः अत्र? केवलं प्र उपसर्गः। वर्तधातोः कः अर्थः? भवति। वर्तते मीन्स् भवति, इस् देर्। प्रवर्तते इत्युक्ते किम्? was. न न न न, प्र उपसर्ग, लङ्गलकाररूपं न। It was there before, like before. प्रवर्तते इत्युक्ते न न न, उपसर्गेन किं भवति? वदतु। Continuous, right? तथा वक्तुं शक्नुमः। प्रवर्तते इस् हैपनिंग। Is happening. कंटिन्यूस् इति प्र उपसर्गेन न भवति, किन्तु वर्तते मीन्स् इस् देर्। That's also in present tense. Pravartate means is happening. Kaksha pravartate. Right? We don't say class is there. Class is happening is more meaningful. Class is going on. Okay. Can we find Varta Dhatu in the Ashtadhyayi? I am not able to find Varta. Vrut iti bhavet tatra. Oh, sorry. Vrut. Okay. Vrut. Tasmadeva kim kurmah? To happen and to be present. Okay, I got it. Vrut. Vartate you can search, I hope. I found Vrut. Yeah. Same. Vartate also you can search the terminal form. The dhatu Ashtadhyayi will also let you search for the terminal forms also, not kevalam dhatu. And you can, that's really handy. Then this tells you that vrata dhatu lat lakara atmane padam prathama purusha ekavachana rupam vartate iti. So if you click on this, it will highlight that word, this guy. Yeah. And if you further click on this, you will get into a lot more detail on the right side. So the lang lakar is avartata. लङ्गलकार रूपम् अस्ति अत्र अवर्तत। स्पष्टं? तर्हि अस्यैव धातोः प्र उपसर्गयुक्तः कश्चन अर्थभेदः। प्रवर्तते इत्युक्ते इस् हैपनिंग, इस् गोइंग ऑन, तस्मिन् अर्थे। तावदेव, न कश्चन। युद्धं प्रावर्तत, युद्धं प्रावर्तत। युद्धम् इत्युक्ते बैटल। सञ्जयस्य युद्धं प्रावर्तत केन सह? सिन्धुराजेन सह। सिन्धुराजः सिन्धुराजेन, चमसः चमसेन। तृतीया एकवचनरूपम्। सिन्धुराजः कस्मात् कुतः? समीपराज्यस्थः सिन्धुराजः। सिन्धुराजः तस्य विशेषणं समीपराज्यस्थः, स्टेइंग इन अ किंगडम नियरबाय। स्थः means of kingdom close by. समीप राज्यस्थः सिन्धुराजः। तेन सह विशेषण विशेष्य भावेन द्वयोः पदयोः तृतीया विभक्त्यन्तं रूपे भवतः। So that saha is same as like grahastha is very similar. Which one? Like stha, like rajyastha, right? Rajyastha. Is it similar to grahastha? बहुत्तमं। गृहस्थः गृहे वसति, बहुत्तमं। गृहस्थः तथैव तादृशमेव रूपम्।
तर्हि विशेषणविशेष्यभावेन समीपराज्यस्थेन सिन्धुराजेन सह युद्धं कस्य सञ्जयस्य समासरूप अस्ति वा? एतत् समस्तं राज्यस्थः समस्तरूपं न प्रायः तद्धितान्तः भवेत् तस्य विषये। तद्धित इत्युक्ते समसनं नास्ति, किन्तु अन्या कापि प्रक्रिया अस्ति इत्येव चिन्तयन्तु। किन्तु एतत् आहत्य समस्तपदं काम्पौण्ड् वर्ड्। तद्धितसमासविषये केवलम् एकवारं सूक्ष्मतया स्थूलतया वदामि। कः भेदः पराग् महोदयेन प्रश्नः तस्मात् कारणात्। यथा वासुदेवः इति पदमस्ति। वासुदेवः इत्युक्ते किम्? वसुदेवस्य अपत्यं। वसुदेवस्य अपत्यं वासुदेवः। हा, तर्हि अत्र समासः अस्ति वा? नास्ति। किन्तु वसुदेवपदस्य एव किञ्चित् परिवर्तनं भूत्वा तस्य नूतनः अर्थः वासुदेवः। एतादृशानि रूपाणि तद्धितप्रत्ययान्तानि इति वदामः। तस्य विषये चिन्ता मास्तु इदानीं, केवलं स्थूलतया अर्थभेदः जानन्तु सर्वे इति। तद्धितनाम्ना कश्चन प्रत्ययः तद्धितप्रत्ययान्तः इत्येव चिन्तयन्तु, न तु समस्तपदं। समासः कदा भवति? पदद्वयमस्ति चेत्। उदाहरणार्थं वसुदेव कुटुम्बकं। वसुदेव इति श्रुतं वा पदम्? अस्य कः अर्थः? वसुदेवस्य कुटुम्बकं मिलित्वा किं भवति? वसुदेवकुटुम्बकं। पदद्वयं, तेषां मेलनं समसनं समस्तपदम् इति भिन्ना प्रक्रिया। अत्र पदद्वयं, तयोः कश्चन सम्बन्धः मिलित्वा एकेन पदेन एव अभिन्नः अर्थः सूचितः भवति। सा प्रक्रिया समासप्रक्रिया। अत्र नूतनपदं नास्ति, केवलं वसुदेवः इत्यस्य किञ्चित् परिवर्तनं जातं, भिन्नः अर्थः वासुदेवः, तद्धितप्रत्ययः। अयं समस्तपदं। Broadly you are getting the difference here. So similarly, कुन्तेः पुत्रः कौन्तेयः। बहु उत्तमं। कुन्तेः पुत्रः तद्धिताः, ते सर्वे तद्धिताः। तद्धितप्रकरणमिति कश्चन महान् प्रकरणमस्ति। तस्य विषये बहु क्लिष्टकरः बहवः अंशाः सन्ति, अनन्तरं द्रक्ष्यामः। तर्हि अत्र अर्थः स्पष्टः। प्रावर्तत, अवर्तत, प्रावर्तत, युद्धं प्रावर्तत। तर्हि एतस्य विषये किं वक्तुं शक्नुमः? प्र उपसर्गः, लङ्लकारः, वर्तधातुः, प्रावर्तत इति एकवचनरूपं। स्पष्टं सर्वं? प्रश्नः अस्ति वा? स्पष्टः? वृत् धातु न वर्त न वृत्। क्षम्यतां, वृत् धातुः। आम्, न तु वर्त। आम्, तत्र किं भवति? व्रत इति वृत् इति अष्टाध्याय्यां दत्तमस्ति। व्यवहारे वर्त् इत्येव भवति तस्य, वर्तते। तस्मात् कारणात् यदा कदापि अहं वर्त धातु इति वदामि, तर्हि व्यवहारलौकिके अस्माकं कृते व्यवहारे तस्य परिवर्तनं भूत्वा वर्त एव भवति। किन्तु साक्षात् धातुपाठे वृत् इत्येव दत्तमस्ति। यत् भवता उक्तं तदेव समीचीनम्। अस्तु, अग्रे किं भवति अत्र? यद्यपि तथापि। भवन्तः जानन्ति अनयोः पदयोः प्रयोगः कथं भवति इति? यद्यपि तथापि इत्युक्ते किम्? If then? यदि तर्हि। When then? Then. यदा तदा। Keep going. यद्यपि, यदि, अपि। If यदि, and Even if. Even if, what's the counter? Same Even as, if, same as. then also. then also. तावदेव. Even if
then then also. also. स्पष्टम्? यद्यपि सञ्जयः भृशम् अयुध्यत तथापि तस्य सैन्यं पराजयम् अलभत. अर्थः स्पष्टः? भृशम् इत्युक्ते ग्रेट् ग्रेट्. भृशम् मीन्स् अ लाट्. ओके. अयुध्यत इत्युक्ते किम्? युधधातुः. युधधातुः प्रायः दिवादिगणस्य युध्यते अयुध्यत इत्युक्ते A lot अर्थः of weapons. न न न He युध्यते had If fought. he does that, क्रियापदं खलु गोकुल महोदय. fight. Fight. हा Fought. क्रिया लाट् आफ् वेपन्स् इति नामपदं खलु. युध्यते इति क्रियापदं. कः अर्थः तस्य? Fought. If Fought a he lot. fight. हा युध्यते इत्युक्ते फैट् फैट्स्. अयुध्यत फॉट. लंग लकार. हाँ पर आत्मनेपद धातुः आत्मनेपदी धातुः तस्मात् कारणात् अयुध्यत. युद्ध धातोः एव युद्धः इति भवति. युद्धः इति इत्युक्ते फैट् और बैटल. तस्य मूल तस्य कस्मात् आगतः? युद्ध धातोः एव. तर्हि अयुध्यत अर्थः स्पष्टः? Mhm. द्रष्टुं शक्नुते अत्र युद्ध धातुः प्रायः दिवादिगणस्य युद्ध दिवादिगणस्य. किमर्थं दिवादिगणः इति अहम् ऊहां कृतवान्. मध्ये यकारः अस्ति. युध्यते यकारः आगच्छति अस्मिन्. नृत्यति दिव्यति तावत्. युध्यते युद्ध इत्युक्ते सम्प्रहारे टु फैट्. प्रहारः ताडनं खलु. प्रहारः सम्प्रहारे सम्यक् प्रहारः टु फैट्. स्पष्टं? तर्हि यद्यपि सञ्जयः भृशम् अयुध्यत तथापि किं भवत्? तस्य सैन्यं पराजयम् अलभत. लभ धातुः लभते प्रथमपुरुष एकवचन रूपं. तस्य लङ्गलकार रूपम् अलभत. स्पष्टं वा? अग्रे किं? बहवः सैनिकाः अम्रियन्त इत्युक्ते किं? लङ्गलकारः Died. तर्हि अस्य एकवचनरूपं किं भवितुमर्हति लट्लकारे? Yes. Mriyate. Mriyate. म्रियत लट्लकारे लट्लकारे किं भवति? वर्तते युध्यते म्रियते. लभते म्रियते म्रियते. न जायते न म्रियते Mriyate va kadaचित्. Amriyata. नायं भूत्वा न म्रियते. भविता न भूयः. अजो नित्यः शाश्वत शाश्वतोऽयं पुराणः न न हन्यते. हन्यमाने शरीरे. वाह क्या बात. उत्तमं बहु उत्तमं. भगवद्गीतायाः श्लोकः खलु. न जायते 219. म्रियते. Chapter 2. म्रियते. Second chapter, right? Second Second chapter, chapter. 19, I think. सेकेंड चैप्टर 219. 19 नास्ति. प्रायः 20 भवति वा? प्रायः 20. 20? पश्यतु. Yeah. Second chapter 20. हा तर्हि म्रियते. म्रियते इत्युक्ते Guide. न Die. dies. Exactly, that's what you said, right? तर्हि न जायते म्रियते वा कदाचित् इति अस्ति खलु. तर्हि तत्र किं जायते? Nobody goes anywhere, nobody dies. No one gets the Nobody died. Nobody acquires No, riches. not born. जायते इत्युक्ते not किं? born and not Born. Jayate means existing, right? No, born. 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 Okay. Born. जन्मः Okay. जातः तस्मादेव. न जायते means to rise, to
to be born. Yeah. Na jayate means na jayate kadachit kaschana. Nobody gets birth. Nobody dies. dies. Mriyate. तस्य बहुवचन रूपं किं भवितुमर्हति? म्रियन्ते Diyante. न जायन्ते न म्रियन्ते जायते वा कदाचित् कदाचित् भवितुमर्हति। म्रियन्ते तर्हि अयम् आत्मनेपद लट्लकार यन्त एकवचनरूपं प्रथमपुरुषः। प्रथम. हा, Rayat. म्रियते धातुः कः अत्र? मृ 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 Myth. पश्यामः। म्रियते मृधातुः प्राणत्यागे प्राणत्यागे अर्थः स्पष्टः? आङ्ग्लभाषायां Died. doesn't say anything, right? Pranatyage. Look at it. I mean, Yeah, the richness is not there, right? it's just not there. It's just like so boring, right? हाँ, तर्हि धातुः मृ धातुः प्राणत्यागे म्रियते इत्युक्ते लट् लकार वर्तमानकाल सूचयति खलु प्रथमपुरुष एकवचनरूपं तस्य च बहुवचनरूपं म्रियन्ते अस्य लङ्गलकाररूपं किं भवितुमर्हति? वर्त वर्तते लभ लभते अवर्तत अलभत तर्हि अस्य अम्रियत. अम्रियत उत्तमं बहु उत्तमम् अम्रियत बहुवचने म्रियन्ते अम्रियन्त म्रियन्त हा तावदेव अम्रियन्त तदेव अत्र दृश्यते अम्रियन्त बहवः सैनिकाः अम्रियन्त सैनिकाः बहुवचनं स्पष्टम्? अग्रे पलायत इत्युक्ते किम्? रन अवे. हा रन छोड़. मराठी भाषायां हिंदी भाषायामपि अस्ति रन अवे Ranachod. पळतो मराठी भाषायां पराग महोदय अस्ति वा खलु? हा, पलायत भाग जाए हिंदी भाषायाम् अस्ति वा? हाँ, पलायन कर गया. पलायन तो अभी उस संस्कृत का डायरेक्ट ही आ गया बट जो तो चुराया हुआ है बट डायरेक्ट कुछ भाग जाना भाग जाना है बट पलायते अस्तु अस्तु Other, it's not in much use in Hindi. Palayan. न Palayan. हा, मराठी भाषायां साक्षात् अस्ति पळतो इति लकारस्य स्थाने लकार अस्ति तत्र So लकारस्य लकार pal dhatu it says to go. I don't know if that is तावदेव पलायते Okay. अत्र स्थापयतु pal. पलायते अस्ति वा? पलायते वा पलायते? पलायत इति Palayat. अस्तु पल्गतौ दश Pal. अत्र पल टु प्रोटेक्ट Pal. To go. पल पलंगतौ पल गम धातु So Hindi time or moment pal probably comes from the same pal. भवेत् जाता है प्रतिक्षणं that which goes That which goes. हाँ हाँ तर्हि अत्र पलायते इति रूपं भिन्नमस्ति सः एव अर्थः अत्र अन्येऽपि गणे एकमस्ति खलु पल् इति चुरादिगणस्य पल् धातोः कः अर्थः रक्षणे इति दत्तं पालयति तद् भिन्नं पालयति भिन्नं पलायते इति भिन्नं तर्हि अर्थः स्पष्टः तस्य विषये किञ्चित् अन्यः अस्ति वक्तव्यः अनन्तरं द्रक्ष्यामः पलायते पलायत तर्हि अत्र क्षम्यताम् पलायत तर्हि अकारः कुत्र गतः आरम्भे अकारः भवेत् खलु अपलायत No, there is no there is no दत्तं नास्ति प्रायः अत्र दोषः भवितुमर्हति पलायत इति किमपि Is it there in Ashtadhyayi? नास्ति अष्टाध्यायीं नास्ति
अष्टाध्याय्याम् अपलत इति भवितुमर्हति। अपलत हम्म। अस्य पल् धातोः गतौ इत्यर्थे अपलत इति भवति। अपलत्, क्षम्यताम्, परस्मैपदी अस्ति खलु, अपलत्। तर्हि पलायते इति स्वार्थे भवितुमर्हति, तस्यापि अपलायत इति भवेत्, न तु केवलं पलायत। प्रायः अत्र दोषः। तर्हि भीतः सञ्जयः, कीदृशः सञ्जयः? भीतः, भीतः इत्युक्ते Fear. स्केर्ड्, स्केर्ड्, fearful. Oh, Peter. Oh, स्केर्ड्। sorry. किमर्थं भीतः? तस्य सैन्यं पराजयम् अलभत, बहवः सैनिकाः अम्रियन्त, तस्मात् भीतः सञ्जयः ran away। किमर्थं? प्राणान् रक्षितुं, रक्षितुं तुमुन्त, तुमुन्त प्रत्ययः, तुमुन् प्रत्ययः। कान् रक्षितुं? यत्र प्राणान्। कुत्र प्राणान्। तुमुन् प्रत्ययान्तपदमस्ति तस्मात् पूर्वं द्वितीयान्तं भवति इति वयं जानीमः खलु। तुमुन् प्रत्ययान्तात् पूर्वं प्राणान्, प्राणः प्राणान्, द्वितीया बहुवचनं, बहुवचन। क्षम्यतां, बहुवचन। द्वितीया विभक्ति बहुवचनं, प्राणान् रक्षितुं। ततः, ततः हा, वदतु। So, but Sanjay is ekavachan, then why prana is not one? Panchapran. Panchapran. Oh, but that way, okay. आमामां, पञ्चप्राणाः, प्राणान् रक्षितुं। उत्तमः प्रश्नः। ततः, ततः इत्युक्ते फ्रम् देयर्, From the, पलायत। अनन्तरं राजभवनम् आगतः सः अन्तःपुरं प्राप्य निरुत्साहतया अशेत। शेते इति लट्लकाररूपं। शेते इत्युक्ते Sleep. स्लीप्स्, शयनं, शेते, शीङ् शयने इति धातु। शीङ् शयने, शीङ् शीयश् निशानेन तद् भिन्नमस्ति। शीङ् शयने इति भवति। स्वप्ने, टु स्लीप्, शीङ् शयने, शी धातुः, तत्र परिवर्तनं भवति किञ्चित्, किन्तु शेते इति रूपमस्ति। शेते, सः शेते मीन्स् ही इस् स्लीपिङ्ग्। So what is puram prapya? द्रक्ष्यामः। तर्हि शेते इत्यस्य शीङ् धातुः एव लङ्लकार एकवचनरूपम् अशेत। स्पष्टम्? एतद् रूपं स्पष्टं वा? केवलम् एतद् रूपं दृष्ट्वा बहु किञ्चित् वयं ज्ञातुं शक्नुमः खलु। लङ्लकारः अन्ते अकार अस्ति, तस्मात् कारणात् आत्मनेपदीरूपम्, एतत् सर्वं मध्ये, तस्मात् पूर्वं नकारः नास्ति, तस्मात् कारणात् एकवचनं, नकारः अस्ति चेत् बहुवचनम्, एतत् सर्वं सामान्यतया ज्ञातुं शक्नुमः। सर्वत्र तथा एव इति नास्ति, किन्तु सामान्यतया एतत् सर्वं ज्ञातुं शक्नुमः। स्पष्टं? तर्हि अशेत, कः सः? सः कः? सञ्जयः। राजभवनम् आगतः सः, सः राजभवनम् आगतः। युद्धक्षेत्रात् भीतः, पलायतः, राजभवनम् आगतः, हैविंग अराइव्ड इन राजभवनं, सः अन्तःपुरं प्राप्य, अन्तःपुरम् इत्युक्ते इनर क्वार्टर्स प्राप्य, हैविंग रीच्ड, निरुत्साहतया अशेत। कथम अशेत? निरुत्साहतया, मीन्स होपलेसली अशेत। भाग्य के क्या किया उन्होंने? चद्दर ओढ़ के सो गए। निरुत्साहतया अशेत, किन्तु तस्य माता आगच्छति इदानीं। मदर डजंट लिव हिम अलोन नाउ। स्पष्टम् एतावत्? तर्हि अशेत, अम्रियन्त, प्रावर्तत, एतानि रूपाणि लङ्लकार रूपाणि, आत्मनेपदरूपाणि। एतत् स्पष्टं वा? तर्हि अग्रे वन्दना महोदय पठतु। रणाङ्गणात् आगतं पुत्रं विदुला दूरात् एव अलोकत। पश्चात् सा पुत्रस्य निकटं गत्वा अब्रूत, सञ्जय, भवादृशं भीरुं पुत्रं प्रापय अहं नितरां लज्जे। भवान्
याव भवान् यावज्जीवं युध्येत इति चिन्तनं मम मनसि अवर्तत। परं भवान् भीरुः इव पलायितः। कुत्र त्वं वीरक्षत्रियकुले अजायथाः। पलायनं न ते भूषणम्। अतः इदानीम् एव युद्धक्षेत्रं प्रतिनिवर्तस्व। मुहूर्तं ज्वलितं श्रेयः न तु धूमायितं चिरम् इति वाक्यं स्मर। पराक्रमेण युध्यस्व इति। तर्हि अर्थ अवगतः वा? रणाङ्गणात् आगतं पुत्रं विदुला माता दूरात् एव अलोकत। लोकते means to see. अलोकत she saw. पश्चात् सा पुत्रस्य निकटं गत्वा अब्रूत। ब्रूते वदति। ब्रूधातुः आत्मनेपदरूपं ब्रूते। अब्रूत सा पुत्रस्य निकटं गत्वा having gone close to. का वदति सा संजय भवादृशं भीरुं पुत्रं प्राप्य अहं नितरां लज्जे। लज्जे इत्युक्ते ashamed. फील शेम क्रियापदं खलु वर्तमानकाल लट्लकाररूपं। नितराम् इत्युक्ते Continuous. Extremely. बहु एक्स्ट्रीम्लि। अहं नितरां लज्जे। कदा प्राप्य? किं प्राप्य? पुत्रं प्राप्य। कीदृशं पुत्रं? भवादृशं भीरुं। भीरुं Scared. Scared. स्केर्ड्। भवादृशं भीरुं पुत्रं प्राप्य अहं नितरां लज्जे। भवान् यावज्जीवं युध्येत इति चिन्तनं मम मनसि अवर्तत। यावज्जीवम् इत्युक्ते जीवं live. Life. यावज्जीवम् as long as you live भवान् युध्येत इति चिन्तनं मम मनसि अवर्तत। अवर्तत वयं जानीमः। सा किं वदति? मम मनसि चिन्तनम् अवर्तत। चिन्तनम् इत्युक्ते विचारः। कश्चन विचारः मम मनसि अवर्तत। किं चिन्तनम् इति कोटेशन् अत्र दत्तमस्ति। भवान् यावज्जीवं युध्येत इति So long as you चिन्तनं। live, you will As fight. long as you live, you shall fight. Fight. विधि विधिलिङ्गलकारः। अत्र अ नास्ति खलु। अयुध्यत इति नास्ति। युध्येत। सम्भावना वदतु, विधि वदतु। युध्येत। विधि। पठेत। क्षम्यतां, पठेत्। पठधातुः परस्मैपदी। पठति पठेत्। किन्तु अत्र आत्मनेपदी। युध्यते युध्येत। कः भेदः अत्रापि? यथा पठधातोः लङ्गलकाररूपम् अपठत्, वृत्तधातोः अवर्त, अन्ते अकारः अस्ति। तादृशमेव रूपम् अत्रापि। पठेत् अत्र अन्ते कः वर्णः? तकारः। अत्र युध्येत अन्ते अकारः। स्पष्टं वा? तर्हि कः अर्थः? युध्येत इत्युक्ते विधिलिङ्गलकाररूपं यावज्जीवं भवान् युध्येत इति मातुः मनसि चिन्तनम् अवर्तत इति सा वदति। भूतकालरूपं वदति सा। किमर्थं भूतकालम्? Because that's what she thought. Yeah. She says, After she saw. I thought. But right now, But he this is came not back. what is happening here. Yeah. Right. In the picture, that's not what she's saying. Avartata. Param bhavan bhiruhu iva palayitah. Param ityukte, here the meaning of param is different. But here the meaning is but, beauty. Param bhavan bhiruhu iva palayitah. You ran as if bhiruhu. Kimartham iva? Like. तर्हि सा इव इति किमर्थं वदति? She has hopes. Bhiru iva palayitah bhavan. She has hopes that he is actually not Bhiru. That's why she's saying like. Putra tvam veera kshatriya kule ajayathaha.
त्वं वीरक्षत्रियकुले अजायथाः इति किं रूपं? जायते इति अस्ति खलु, Yeah. तस्य भूत लङ्गलकार मध्यमपुरुष एकवचनरूपं। मध्यम पुरुष मध्यमपुरुष एकवचन लङ्गलकाररूपं जायते। यथा अजायत इति प्रथमपुरुष, अजायत तस्य मध्यमपुरुष अजायथाः इति। because of त्वं बिकास् आफ् किं? त्वं त्वं आमामामां सत्यं। जी प्रीणने न न जी इति प्रायः दीर्घत्र जायते एव द्रक्ष्यामः। जायते जन्धातु, क्षम्यतां, जन्धातोः रूपाणि। जायते तत्र परिवर्तनमस्ति। जायते इत्यस्य अजायत अजायथाः लङ्गलकार So आत्मनेपद। Jan dhatu is similar like Janani and all. They all are सत्यं derived. Okay. सत्यं सत्यं। जनकः फादर, वन ही गिव्स बर्थ, जनकः। यथा पठति चालयति चालकः, पठति पाठकः, तथा जन्धातुः जनकः जननी। जन्म अस्मात् धातोः एव आगताः ते शब्दाः। तर्हि अत्र अजायत अजायथाः इति रूपं स्पष्टं। माता वदति अजायथाः कुत्र? वीरक्षत्रियकुले। पलायनं न ते भूषणं। भूषणम् इत्युक्ते ऑर्नामेंट। ते इति किमस्ति? ते तव, षष्ठीविभक्तिरूपं। तव इत्यस्य पर्यायपदमस्ति खलु ते इति, अस्माभिः पठितं पूर्वं। युष्मत्पदस्य षष्ठीपदं Yeah, ma'am. ते तव। तव पलायनं न तव भूषणम् इत्येव अर्थः। अर्थः स्पष्टः? अतः इदानीम् एव युद्धक्षेत्रं प्रतिनिवर्तस्व। वृत धातु एव, नि उपसर्ग प्रति उपसर्ग, उपसर्गद्वयं। प्रति नि उपसर्ग वृत धातोः मध्यमपुरुष एकवचन लोटलकार रूपं। युध्यस्व, वर्तस्व, लभस्व, कुरुष्व, तत्कुरुष्व मदर्पणं। भगवद्गीतायां यत्करोषि यदश्नासि यज्जुहोषि ददासि यत यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं कुरुष्व वर्तस्व। तत्र प्रति नि उपसर्गः। प्रतिनिवर्तस्व इत्युक्ते किं? गो बैक। प्रतिनिवर्तस्व, गो बैक टू द युद्धक्षेत्रम्। अर्थः स्पष्टः वा? अतः इदानीमेव, रैट् नाउ, युद्धक्षेत्रं प्रतिनिवर्तस्व इति लोटलकार रूपं। स्व, स्व इति कुत्र आगच्छति? लोट्लकारे। जायस्व, स्पष्टं? लोट्लकारे आत्मनेपदरूपाणाम् इति अस्माभिः पूर्वं पठितं खलु, लोट्लकाररूपम् आत्मनेपदधातूनां। पुनरेकवारं द्रक्ष्यन्तु सर्वेषाम्। I think you are learning a lot of these new things in the last few classes. So this is a patch you should go a little more carefully and do a lot of recap. Okay, so if you pass through and come out successfully without losing confidence that there is just too much in Sanskritam and too confusing, then it'll be good for the sake of simplicity. But there is a lot of different dimensions here. So try to recap wherever something comes up. Okay, Yudhyasva, where does it come? We can also maybe spend a little more time sometime just to recap everything together in one shot. But meanwhile, please go through it and recap. Muhurtam jwaritam shreyaha natu dhumayitam chiram iti vakyam smara. Muhurtam jwalitam shreyaha natu dhumayitam chiram iti kashchana uktihi suktihi asti. इति वाक्यं स्मर। पराक्रमेण युध्यस्व, पुनरेकवारं सु आगच्छति खलु अत्र। युध्यस्व, युध्यस्व विगतज्वरः भगवद्गीतायामपि अस्ति। यं यं वापि स्मरन् Yeah, get up and do the. do Prathama, first chapter, right? अष्टमोऽध्याये अस्ति। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च। युध्यस्य विगतज्वरः
प्रथमे नास्ति। प्रथमाध्याये श्रीकृष्णभगवान् किमपि न वदति, स वदति न एव। युद्धस्व विगतज्वरः प्रायः तृतीयोऽध्यायस्य 30तमः श्लोकः, 330। Can someone check? Verse 330. Chapter 3, verse 30. अस्ति खलु, युद्धस्व विगतज्वरः। Yes, yes. दृश्यते वा? Yes. 30, yeah. So युद्धस्व विगतज्वरः means without getting restless, fight. ज्वरः इति शब्दः अस्ति खलु अस्माकम् अन्यासु भाषासु अपि, means fever. Fever. Fever means ज्वरः. विगतज्वरः means get out of the fever. He had fever, right? When he saw he was sweating. he was sweating. He has very high temperature, 105 almost. So he is saying vigatajvarah yuddhyasva. How? Nirashihi nirmamaha bhutva. Don't worry about what's happening in the future. Nirmamaha, don't worry about this is mine. Mamatvam tejatu nirmamaha bhutva. Yuddhyasva vigatajvarah. Katham? Sarvani karmani mayi sanyasya. Resign all of your activities in me. Atma chetasa, adhyatma chetasa, with this mind united in this knowledge. Nirashihi nirmamaha bhutva yuddhyasva vigatajvarah. It's a very, very, very powerful line. This I oftentimes use this in my Balvihar classes. If there is one pair of words which kind of summarizes, there are like few of these in Bhagavad Gita. This is one of them. What did Sri Krishna tell Arjuna? One thing he told is fight. Don't just keep on studying Bhagavad Gita, Adhyatma. Fight. How? Vigatajvarah. So very, very nice. Yuddhyasva. Spashtama. So what is, sorry, swa indicates what again? Swa? Swa is madhyama purusha lotalakara ekavachana. Lotalakara, got it. Okay. अत्र अस्ति खलु जायस्व, युद्धस्व, वर्तस्व. Okay, got it. आज्ञा लोट्लकार. मध्यम पुरुष, डायरेक्टली, नो कन्फ्यूजन. भवान् कुर्यात् तादृशं नास्ति. यु युद्धस्व. तर्हि कुत्र? पराक्रमेण युद्धस्व इति माता वदति. स्पष्टम्? चिरम् इत्युक्ते कुत्र? Idanim? No. This we'll look at later. I think there is a little more there. Chiram means immediately. Okay. Chiram means no. Chiram might mean for long time also, or Chiram has actually opposite meanings also. Chiram sometimes means right away. Chiram sometimes means for a long time. It's a very little tricky word. So leave this one aside at the moment. This kashchana vakyam smara parakramena yuddhyasva iti. युद्धस्व इति स्पष्टम्? अजायथाः. तर्हि अग्रे गौरङ्ग महोदय पठतु. तदा सञ्जयः अम्ब शत्रुसैन्यम् अस्माकं सैन्यस्य अपेक्षया बृहत् शक्तियुक्तं च अस्ति, अतः एव वयं पराजयामहि. अग्रे बृहतः सैन्यस्य संग्रहं कृत्वा विजयं लप्स्ये. अद्य यदि तत्र गच्छेयं तर्हि अवश्यम् एव म्रियेय इति अवदत्. तर्हि अत्र स्थूलाक्षरैः के शब्दाः? सञ्जय किं वदति? अम्ब शत्रुसैन्यम् अस्माकं सैन्यस्य अपेक्षया बृहत् शक्तियुक्तं च अस्ति. More powerful, a lot more powerful than us. अस्माकं सैन्यस्य अपेक्षया शत्रुसैन्यं बृहत् शक्तियुक्तम् अस्ति, अतः एव वयं पराजयामहि इति किं पदम्? अत्रापि जी धातुः जयते, जयति, क्षम्यतां, जयते भवति वा? जयते. परा उपसर्ग जयामहि. मही तादृशं रूपं पूर्वं दृष्टं वा कुत्रापि? महे इति दृष्टं प्रायः. वन्दामहे. Something to do with Mahesh. न, महाईश इति भिन्नं.
सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै। कृपावहे कृपावहे तत्र है इति अस्ति, तस्यापि अस्ति, मही इति किञ्चित् अस्ति, अत्र पश्यन्तु। धीमहि तद् भिन्नं, तदपि भिन्नं। जयामहि इति पश्यन्तु अत्र। अत्र अस्ति अभिभवे, जी अभिभवे, हाँ जी अभिभवे अत्र जयेव जया जयेतम् ओ इति जयति अस्ति परस्मैपदी, तथा न पराजय इति आत्मनेपदरूपं भवति, तस्य लभ इति द्रक्ष्यामि, रूपम् एव लङ्गलकार इत्यत्रापि अस्ति। लभेमहि तत्र लभे इति अस्ति, एकारः अस्ति, एकारः। लभामहि लभेमहि अन्ते, एकवारं सर्वाणि रूपाणि दर्शयामि। उत्तमपुरुष बहुवचन। लट् लकारे किं भवति? लभावहे लभामहे इति स्पष्टं, केवलम् एकारः, लभावहे लभामहे। तदनन्तरं लोट् लकारे किं भवति? लभावहै लभामहै करवावहै सह वीर्यं करवावहै, लोट् लकार। तत्र एकारः, लभावहै लभामहै, स्पष्टं। लङ्गलकारे विधिलिङ्गलकारे च हि आगच्छति, लभामहि लभेमहि लभावहि लभेवहि। विधिलिङ्गलकारे एकारः दृश्यते सर्वत्र, लभेत लभेयाताम्, एकारः एकारः दृश्यते खलु। तर्हि लभामहि, अन्ते महि अस्ति, मध्ये एकारः नास्ति चेत् लङ्गलकार इति चिन्तयामः, टेक्निक्। तर्हि अत्र किं भवति? पराजयामहि, लङ्गलकाररूपम्। तर्हि अत्र अकारः कुत्र गतः इत्युक्ते परा उपसर्गात् अनन्तरम् अकारः आगतः। अत्र परा इत्यत्र यः आकारः, तेन मिलित्वा सन्धिं भूत्वा पराजयामहि इति अभवत्। परा आकारः, तस्मात् परम् अकारः, परा अजयामहि पराजयामहि, so that got the akara got absorbed here. Whenever there is upasarga, the akara of langa lakara doesn't come before upasarga, it comes after upasarga. It comes right before the dhatu always. Is that fact clear? Like alabhata, a came where? Right before labha, लभ lab dhatu. Atra dhatu kam ji dhatu, ji jayate. Jaya, right before that akara came. Before that came para. That akara of langa and para that got absorbed. So parajayamahi iti langa lakara rupam. Spashtam? Agre brahatah sainyasya sangraham kratva vijayam lapse. Agre, in future. Lapse, labhe lapse. Patati patishyati. Aham pathe patishye. लप्स्ये इति लबधातु एव लृट् लकार उत्तम पुरुष रूपम। लृट् लकार कुत्र गतः? लप्स्ये, लृट् लकार। I will obtain in future. स्पष्टं वा? लप्स्ये इति किं रूपं? लृट् लकार, भविष्यत्कालः, पठिष्यति, लप्स्ये इति उत्तम पुरुष। स्पष्टं वा? तर्हि किं करिष्ये अहं? विजयं लप्स्ये। कदा? अग्रे। कथं? बृहतः सैन्यस्य संग्रहं कृत्वा। I will get more सैन्याः and then विजयं लप्स्ये। इदानीम् अहं किं करिष्यामि? शेते। Right now, don't bother me. अद्र यदि तत्र गच्छेयं तर्हि, अद्य यदि तत्र गच्छेयम्, अद्य तर्हि किं भवेत्? अवश्यम् एव म्रियेय। I will अवश्यं die. म्रियेय। किं रूपम्? एकारः अस्ति चेत् विधिलिङ्गलकारः, संभावना। एकारः म्रियेय, म्रियते इत्यस्य विधिलिङ्ग
रूपम् म्रियते खलु अस्माभिः दृष्टम् इदानीमेव म्रियते आम् तस्य विधिलिङ्ग उत्तमपुरुष एकवचन रूपं म्रियेय दृष्टं वा अहं म्रियेय कदा यदि अत्र अहं गच्छेयम् इदानीमेव तर्हि अवश्यमेव म्रियेय सम्भावना दिस् विल् हैपन् टु मी ऐ विल् डाई स्पष्टं तर्हि एतादृशानि रूपाणि सन्ति तर्हि किं कुर्मः एतेषां यथा अहं पूर्वम् उक्तवान् अत्र शब्दमञ्जर्याम् एकवारं spend some good time on Shabdamanjari for this chapter for the general recap because we are now in a phase where you have to kind of get the overall suffixes and how they work. Okay. अत्र प्रायः गतकक्षायामपि अहं दर्शितवान् खलु अत्र पश्यन्तु प्रत्ययाः सन्ति खलु अत्र परस्मैपदप्रत्ययः आत्मनेपदप्रत्ययः so take one dhatu do one homework this time pick one परस्मैपद धातुः पदधातुः one आत्मनेपदी धातुः तेषां रूपाणि सर्वेषु लकारेषु लिखन्तु पठ धातोः पठ इति अहं वदामि तं धातुं मा स्वीकरोतु अन्यं धातुं स्वीकृत्वा रूपाणि लिखन्तु पठधातुः किं किं भवति पठति पठतः पठन्ति पठसि एतादृशानि रूपाणि खलु लङ्गलकारे अपठत् अपठताम् अपठन् अपठः अपठतम् अपठत एतादृशं भवति पठतु पठतां पठन्तु केवलं पठ इति अत्र पठतं तथैव लभ धातुः अस्ति चेत् लभते लभेते लभन्ते लभसे लभेते लभद्वे एतादृशानि रूपाणि भवन्ति रूपाणि लिखन्तु अत्र ये प्रत्ययाः सन्ति कथम् एतेषां प्रत्ययानां तत्र प्रयोगः दृश्यते इत्यस्य चिन्तनं करोतु Are you following or shall I say No, avagatam. What is the page number, Sanjay? This is 111 I think 111 in my book in your books it might be a little bit here and there 111 तिगन्त प्रकरणम् इति अस्ति तस्य प्रारम्भे एव अस्ति तिगन्त प्रकरणं page 111 I think. So what you do is take one parasmaipadi dhatu. First you write forms in only these four lakaras. The beauty of Sanskritam is only these four lakaras are most commonly used. And there is lut also. Don't worry about lut bhavishyat kara right now. Lut, lot, langa, vidilinga. Four of them have same terminals in almost all dhatus. Okay. So take like Patha example I gave, Patati Patata. So for in these four lakaras, write the forms. Likewise, take an Atmanepadi dhatu. I gave example of Labha. You can take Varta, Vanda, you can pick whatever. And write forms first in all these four lakaras. Then come to this page and see how these terminals are showing up in those forms. Okay, because it's not exactly aligned always. Like here it says Eat, and the form actually is Pathet. Now pathet, there is a sandhi karyam happening there. Patha it pathet iti. That's what happened. So get a little bit used to, okay, why is it here? And although in the actual form there is no it, it's pathet, right? So what happened to the e? Think about that a little bit. Clear? Likewise, over here it's sa. The actual form is apataha. Apataha. But here there is sa. Sa appears as a visarga there. Wherever there is sa, just by sa itself, it always appears as visarga. Ending sa you will not see in Samskrita Bhasha anywhere. You will not find a word which has only sa at the end. The sa immediately becomes visarga. Okay. So this is apataha. So think about this. Why is this sa here and not appearing there? Why there is e not appearing there? So once you get that pattern, minimal sandhi that you'll understand, that is essential for understanding dhatu rupani. Do the same thing for this also. Like yudhyasva, vartasva, it's coming over here. And think about the forms like here it is mahe and here it is mahai, whereas there is mahi and imahi. These two are similar.
these two are kind of similar, but there is mahe, here it is mahai. So get used to the pattern and how these terminals are showing up in those final forms. Good enough, simple exercise, but this is important. Once you get a little comfortable with this, don't expect that you will remember this in 1 week. I'll 100% assure you, you will keep forgetting it. Every week you will forget it. What do we have to do? Every week revise it. And then it will become part of your knowledge base and it will come handy. This is some good investment with huge ROI. I can tell you that much. स्पष्टम्? तर्हि अत्रत्य अध्यायेषु ये अभ्यासाः सन्ति तान् अपि कुर्वन्तु गृहपाठरूपेण. There is no class next week, by the way. I think we have Balvihar also chutti. So we'll also take a break. So use these 2 weeks now to recap everything we have studied, primarily for these forms. So definitely 18th chapter that we studied today, अत्रत्य ये अभ्यासाः तान् गृहपाठरूपेण कुर्वन्तु. तथैव यथा अहम् इदानीमेव उक्तवान् तमपि गृहपाठरूपेण कुर्वन्तु. स्पष्टम्? स्पष्टम्. अस्तु, तर्हि समापयामः. अन्तिमां प्रार्थनां करोतु कापि. कः करोति? अहं करोमि. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ. श्रीगुरुभ्यो नमः. हरिः ॐ. नमः सर्वेभ्यः पुनरेकवारं धन्यवादाः. अग्रिमे कक्षा न भविष्यति, तस्मात् परं मेलिष्यामः. धन्यवादाः. हरि ओम्. हरि ओम्.